परित्राणाय साधूनां विनाशाय ते दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे संभवामि युगे युगे यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् येषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य हि मोक्षति स्थित्वा सामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति लोकेऽस्मिन् विविधानिष्ठां पुराप्नोता मया नसो ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम् अन्ना भवति भूतानि पर्जन्यादन्नसम्भवः यज्ञा भवति पर्जन्यो यज्ञकर्मा समुद्वः एवं प्रवर्तितं चक्रं नानुवर्तयते हयाम् अहायु इन्द्रियारामो मोहं पार्थ सजेवते यज्ञदा शरदि श्रेष्ठः तत्त्वदेवो जनो च स्वयं प्रमाणं कुरुते लोकस्तनुवर्तते मयि सर्वाणि कर्माणि सन्न्यक्ष्यात्मचेतसा निरासे निर्ममो भूत्वा ध्यायतो विषयान् पुंसां सङ्गतेषोपध्यायते सङ्गासञ्जायते कामः क्रामा क्रोधो विजायते क्रोधा भवति सन्मोहा सन्मोहा श्रुतिनिभ्रमः श्रुतिभ्रंशा बुद्धिनाशो बुद्धिनाशा प्रणश्यति बुद्धिनाशा प्रणश्यति सर्वधर्मा परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा सृजः ब्रह्मार्पणं ब्रह्महाविं ब्रह्माग्नो ब्रह्मणामृतं ब्रह्मैव तेन कर्तव्यं ब्रह्मकर्मा समाधिना यज्ञशिष्टासिना सन्तो मृच्छन्ते सर्वकिल्बिषै भुञ्जते ते त्वहं पापा ये च चमचात्मकारणं यज्जुरोषि यदस्नासि यज्जुरोषि ददासन् यत्तपस्ससि कौन्तेय तत्पुरुषमदर्पणम् अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणाप्राणसमायुक्तं प्रचावर्णं स्वयामृतम्।